ओं श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओं। अथ श्री दत्तात्रेयकवचम्। ओं श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः पायात् दिगम्बरो गुह्यं नृहरिः पातु मे कटिं नाभिं पातु जगत्स्रष्टो दरं पातु दलोदरः कृपालुः पातु हृदयं षट्भुजः पातु मे भुजौ शक्कुण्डी शूलडमरु शङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखं जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक् नासिकां पातु गन्धात्मा पातु पुण्यश्रवाः श्रुति ललाटं पातु हंसात्मा शिरः पातु जटाधरः कर्मेन्द्रियाणि पात्वेसः पातु ज्ञानेन्द्रियाण्यजः सर्वान्तरोऽन्तःकरणं प्राणान् मे पातयोगिराट् उपरिष्टदधस्ताच्छ पृष्ठतः पार्श्वतोऽग्रतः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु धनधान्यगृहक्षेत्र स्त्रीपुत्र पशुकिङ्करान् ज्ञातींश्च पातु मे नित्यमनसूयानन्दवर्धनः बालोन्मत्तपिशाचेभो द्युनिट् सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः य एतद्दत्तकवचं सन्नह्यातु भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेतु इति श्री वासुदेवानन्दसरस्वती विरचितं श्री दत्तात्रेयकवचं सम्पूर्णं। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओं नमः शिवाय।